ತತ್ವಜ್ಞಾನ ಉತ್ಪತ್ತಿ. ಶ್ರೀಹರಯೇ ನಮಃ. ಗೋಪಿಕಾ ಜೀವನಸ್ಮರಣಂ ಗೋವಿಂದ ಗೋವಿಂದ. ಶುದ್ಧ ನಿಷ್ಕಾಮಧರ್ಮೈಃ ಪ್ರವರಗುರುಗಿರಾ ತತ್ಸ್ವರೂಪಂ ಪರಂತೆ ಶುದ್ಧಂ ದೇಹೇಂದ್ರಿಯಾದಿವ್ಯಪಗತಮಖಿಲ ವ್ಯಾಪ್ತಮಾವೇದಯಂತೆ ನಾನಾತ್ವಸ್ಥೌಲ್ಯಕಾರ್ಷ್ಯಾದಿತು ಗುಣಜವಪುಃ ಸಂಗತೋ ಧ್ಯಾಸಿತಂ ತೇ ವಹ್ನೇರ್ದಾರುಪ್ರಭೇದೇಷ್ವಿವ ಮಹದಣುತಾ ದೀಪ್ತತಾ ಶಾಂತತಾದಿ ಆಚಾರ್ಯಾಖ್ಯಾದರಸ್ಥಾರಣಿಸಮುನಮಿಲಚ್ಛಿಷ್ಯರೂಪೋತ್ತರಾರಣ್ಯಾವೇದೋದ್ಭಾಸಿತೇನ ಸ್ಫುಟತರ ಪರಿಬೋಧಾಗ್ನಿನಾ ದಹ್ಯಮಾನೆ ಕರ್ಮಾಲೀವಾಸನಾ ತತ್ಕೃತತನುಭುವನ ಭ್ರಾಂತಿಕಾಂತಾರಪೂರೆ दाह्याभावेन विद्या शिखिनि च विरते त्वन्मयी खल्वस्था एवं त्वत्प्राप्तितोऽन्यो नहि खलु निखिलक्लेशः नेरुपायो नैकान्तात्यन्तिकास्ते कृषिवदगदषाड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धत्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं चिन्धिबन्धं वरदकृपणबन्धो कृपापूरसिन्धो याथार्थ्या त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवति च भिदा तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नापरो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेर्न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्ठास्त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यां मंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वां च जानन्ति केचित् कष्टं वन्ध्यशमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामा सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तान्न वाचं भ्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावस्त्वदनुभजनमेवाद्रिये चैत्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुतिगुणकर्मानुकीर्त्यादरोऽपि
यद्यल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मा दिशु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोमव्रतनियमतपःसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश।